ओम नमो भगवते वासुदेवाय। श्री श्री गीता महात्म्य। श्री वैष्णवीय तंत्र सार गीता महात्म्य। ओम नमो भगवते वासुदेवाय। ऋषि उवाच गीतायाश्चैव महात्म्यं यथावत् सूतमे वद पुरा नारायण क्षेत्रे व्यासेन मुनिनोदितं। सूतवाच भद्रं भगवता पृष्टं यद्विगुप्ततमं परं शक्यते केन तद्वुक्तं गीता महात्म्यमुत्तमं। कृष्ण जानाति वै सम्यक् किंचित् कुन्तीसुतः फलं व्यासो वा व्यासपुत्रो वा याज्ञवल्क्योऽथ मैथिलः। अन्ये श्रवणतः श्रुत्वा लेशं संकीर्तयन्ति च तस्मात् किंचित् वदामि अत्र व्यासस्यान्मया श्रुतं। सर्वोपनिषदगावो दोग्धा गोपालनन्दनः पार्थवत्स सुधीर्भोक्ता दुग्धं गीतामृतं महत्। सारथ्यमर्जन स्यादौ कुर्वन् गीतामृतं ददौ लोकत्रयोपकाराय तस्मै कृष्णात्मने नमः। संसारसागरं घोरं तर्तुमिच्छति यो नरः गीतानावं समासाद्य पारं याति सुखेन सः। गीता ज्ञानं श्रुतं नैव सदैवाभ्यासयोगतः मोक्षमिच्छति मूढात्मा याति बालकहास्यताम्। ये शृण्वन्ति पठन्त्येव गीताशास्त्रमहर्निशं न ते वै मानुषा ज्ञातेव रूपान् संशयः। गीता ज्ञानेन संबोधं कृष्ण प्रहार्जुनाय वै भक्तितत्त्वं परं तत्र सगुणं वाथ निर्गुणं। सोपानाष्टादशैरेवं भक्तिमुक्तिसमुच्छ्रितैः क्रमशो चित्तशुद्धिः स्यात् प्रेम भक्त्यादि कर्मणि। साधोर्गीताम्बसि स्नानं संसारमलनाशनं श्रद्धाहीनस्य तत्कार्यं हस्ति स्नानं वृथैव तत्। गीतायाश्च न जानाति पठनं नैव पाठनं स एव मानुषे लोके मोघकर्मकरो भवेत्। तस्मात् गीतां न जानाति नाधमस्तत्परो जनः धीक् तस्य मानुषं देहं विज्ञानं कुलशीलताम्। गीतार्थं न विजानाति नाधमस्तत्परो जनः धीक् शरीरं शुभं शिलं विभवं तद्गृहाश्रमम्। गीताशास्त्रं न जानाति नाधमस्तत्परो जनः धीक् प्रारब्धं प्रतिष्ठां च पूजां मानं महोत्तमम्। गीताशास्त्रमतिर्नास्ति सर्वं तन्निष्फलं जगुः धीक् तस्य ज्ञानदातारं व्रतं निष्ठां तपो यशः। गीतार्थपठनं नास्ति नाधमस्तत्परो जनः गीता गीतं न यज्ज्ञानं तद्विद्यासुरसम्मतं। तन्मोघं धर्मरहितं वेद वेदान्तगर्हितं तस्मात् धर्ममयी गीता सर्वज्ञानप्रयोजिका। सर्वशास्त्र सारभूता विशुद्धा सा विशिष्यते। योधीते विष्णुर्पर्वाय गीतां श्रीहरिवासरे सपञ्जाग्रं चलं तिष्ठं शत्रुभिर्न सह्रियते। शालग्राम शिलायां वा देवागारे शिवालये तीर्थे नद्यां पठेत् गीतां सौभाग्यं लभते ध्रुवम्। देवकीनन्दनः कृष्णो गीता पाठेन तुष्यति यथा न वेदैर्दानेन यज्ञतीर्थव्रतादिभिः। गीताधीता च येनापि भक्तिभावेन चेतसा वेदशास्त्र पुराणानि तेनाधीतानि सर्वशः। योगस्थाने सिद्धपीठे शिलाग्रे सत्सभासु च यज्ञे च विष्णुभक्ताग्रे पठन् सिद्धिं परां लभेत्। गीता पाठं च श्रवणं यो करोति दिने दिने क्रतवो बाजी मेधाद्य कृतास्तेन सदक्षिणः। यो शृणोति च गीतार्थं कीर्तयेत् वै परं श्रावयेत् च परार्थं वै स प्रयाति परं पदं। गीतायाः पुस्तकं शुद्धं योर्पति एव सादरात् विधिना भक्तिभावेन तस्य भार्या प्रिया भवेत्। यशः सौभाग्यमारोग्यं लभते नात्र संशय दयितानां प्रियो भूत्वा परमं सुखमश्नुते। अभिचारोद्भवं दुःखं बरसापगतं च यत् नोपसर्पति तत्रैव यत्र गीतार्चनं गृहे। तापत्रयोद्भव पीडा नैव व्याधिर्भवेत् क्वचित् न शापो नैव पापं च दुर्गतिर्नरकं न च। विस्फोटकादो देहेन बाधन्ते कदाचन लभेत् कृष्णपदे दास्यन् भक्तिं च व्यभिचारिणीं। जायते सततं सख्यं सर्वजीवगणैः सह प्रारब्धं भुञ्जतो वापि गीताभ्यासरतस्य च। समुक्तः सुखी लोके कर्मणा नोपलिप्यते महापापाति पापानि गीताध्यायी करोति चेत् न किंचित् स्पृश्यते तस्य नलिनी दलमंबसा। अनाचारोद्भवं पापमवाच्यादि कृतं च यत् अभक्ष्य भक्षजं दोषम स्पर्श स्पर्शजं तथा ज्ञानाज्ञान कृतं नित्यमिन्द्रियैर्जनितं च यत् तत्सर्वं नाशमायाति गीता पाठेन तत्क्षणात्।
सर्वत्र प्रतिभुक्त्वा च प्रतिगृह्य च सर्वश गीतापाठं प्रकुर्वान् न लिप्यते कदाचन रत्नपूर्णां महिं सर्वां प्रतिक्रिया विधानता गीतापाठेन चैकेन शुद्धस्फटिकवत् सदा यस्यान्तकरणं नित्यं गीतायां रमते सदा ससाग्निक सदा जापि क्रियावान् स च पंडितः दर्शनीय स धनवान् स योगी ज्ञानवानपि स एव याज्ञिको याजि सर्ववेदार्थदर्शकः गीतायाः पुस्तकं यत्र नित्यपाठश्च वर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि भूतले निवसन्ति सदा देहे देशेषेऽपि सर्वदा सर्वे देवाश्च ऋषयो योगिनो देहरक्षकः गोपालो बालकृष्णोऽपि नारदोद्धव पार्षदैः सहायो जायते शीघ्रं यत्र गीता प्रवर्तते यत्र गीता विचारश्च पठनं पाठनं तथा मोदते तत्र श्रीकृष्णो भगवान् राधया सह श्री भगवान कृष्ण उवाच गीता में हृदय पार्थ गीता में सारमुत्तमं गीता में ज्ञानमत्युग्रं गीता में ज्ञानमव्ययं गीता में चोत्तमं स्थानं गीता में परमं पदं गीता में परमं गुह्यं गीता में परमो गुरुः गीताश्रयं तिष्ठामि गीता में परमं गृहं गीता ज्ञानं समाश्रित्य त्रिलोकीं पालयाम्यहं गीता में परमा विद्या ब्रह्मरूपा न संशय अर्धमात्राहारा नित्यमनिर्वाच्य पदात्मिका गीता नामानि वक्ष्यामि गुह्यानि शृणु पाण्डव कीर्तनात् सर्व पापानि विलयं यान्ति तत्क्षणात् गंगा गीता च सावित्री सीता सत्या पतिव्रता ब्रह्मावली ब्रह्म विद्या त्रिसंध्या मुक्ति गेहिनी अर्धमात्रा चिदानंद भवग्नि भांति नाशिनी वेदत्रयी परानंद तत्वार्थ ज्ञान मंजरी इत्येतानि जपे नित्यं नरो निश्चलमानस ज्ञान सिद्धिं लभेन् नित्यं तथान्ते परमं पदं पाठे समर्थ संपूर्ण तथोर्ध पाठमाचरेत् तथा गोदानजं पुण्यं लभते नात्र संशय त्रिभागं पठमानस्तु सोमयाग फलं लभेत् सरंशं जपमानस्त गंगास्नानं फलं लभेत् तथाध्यायद्वयं नित्यं पठमान निरन्तरम् इन्द्रलोकमवाप्नोति कल्पमेकं वसेत् ध्रुवम् एकमध्यायकं नित्यं पठते भक्ति संयुत रुद्रलोकमवाप्नोति गणो भूत्वा वसेचिरम् अध्यार्धं च पादं वा नित्यं य पठते जनः प्राप्नोति रविलोकं स मन्वन्तरा समहाशतं गीतायाः श्लोकदशकं सप्तपञ्चचतुष्टयं त्रिद्येकमेकमर्धं वा श्लोकानां यः पठेन्नरः चन्द्रलोकमवाप्नोति वर्षाणां मयुतं तथा गीतार्थमेकपादं च श्लोकमध्यायमेव च स्मरं त्यक्त्वा जनो देहं प्रयाति परमं पदम् गीतार्थमपि पाठं वा शृण्वादन्तकालतः महापातकयुक्तोऽपि मुक्तिभागी भवेत् जनः गीतापुस्तकसंयुक्तः प्राणां त्यक्त्वा प्रयाति वैकुंठं समवाप्नोति विष्णुना सह मोदते गीताध्याय समायुक्त मृतो मानुषतां व्रजेत् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमां गीतोत्तारो संयुक्त म्रियमानो गतिं लभेत् यद् यद् कर्म च सर्वत्र गीतापाठ प्रकीर्तिमत् तत्तत् कर्म च निर्दोषं भूत्वा पूर्णत्वमाप्नुयात् पितॄनुद्दिश्य यः श्राद्धे गीतापाठं करोति संतुष्टः पितरस्तस्य निरयाद् यान्ति स्वर्गतिं गीतापाठेन सन्तुष्टः पितरः श्राद्धतर्पितः पितृलोकं प्रयान्ति एव पुत्राशीर्वाद तत्परः गीतापुस्तकदानं च धेनुपुच्छ समन्वितं कृत्वा च तद्दिने सम्यक् कृतार्थ जायते जनः पुस्तकं हेम संयुक्तं गीतायाः प्रकरोति यः दत्त्वा विप्राय विदुषे जायते न पुनर्भवं शतपुस्तकदानं च गीतायाः प्रकरोति यः स याति ब्रह्मसदनं पुनरावृत्ति दुर्लभम् गीतादान प्रभावेन सप्तकल्पमितः समः विष्णुलोकमवाप्यान्ते विष्णुना सह मोदते सम्यक् श्रुत्वा च गीतार्थं पुस्तकं यः प्रदापयेत् तस्मै पृथः श्री भगवान् ददाति मानसेप्सितं देहं मानुषमाश्रित्य चातुर्वर्णेषु भारत न शृणोति न पठति गीतामृत रूपिणीं हस्त्वात्वेक्तामृतं प्राप्त स नर विषमश्नुते जनः संसार दुःखार्थ गीता ज्ञानं समालभेत् पीत्वा गीतामृतं लोके लब्ध्वा भक्तिं सुखी भवेत् गीतामाश्रित्य बहुवो भुवजो जनकादय निर्धूत कल्मषालोके गतास्ते परमं पदं गीतासून विशेषोऽस्ति जनेषु चारकेषु च ज्ञानेष्वेव समग्रेषु समा ब्रह्मस्वरूपिणी योऽभिमानेन गर्भेण गीतानिन्दं करोति च समेति नरकं घोरं यावदाहुत संप्लवम् अहंकारेण मूढात्मा गीतार्थं नैव मन्यते कुम्भिपाकेषु पच्यते यावत् कल्पक्षयो भवेत् गीतार्थं वाच्यमानं यो न शृणोति समीपतः स सूकरभमं योनिमनिकामधिगच्छति चौर्यं कृत्वा च गीतायाः पुस्तकं यः समानयत् न तस्य सफलं किञ्चित् पठनं च वृथा भवेत् यः श्रुत्वा नैव गीतार्थं मोदते परमार्थतः नैव तस्य फलं लोके प्रमथ्यस्य यथा श्रमः गीतां श्रुत्वा हिरण्यं च भोज्यं पट्टाम्बरं तथा
निवेदयेत् प्रदानार्थं प्रीतये परमात्मनः वाचकं पूजयेत् भक्त्या द्रव्य वस्त्रादुपस्करैः अनेकैर्बहुधा प्रीत्या तुष्यतां भगवान् हरि। सूतवाच महात्म्यमेतद् गीतायाः कृष्णप्रोक्तं पुरातनं गीतान्ते पठते यस्तु यथोक्तफलभाग भवेत्। इति वैष्णव्यतन्त्रसारे श्रीमद्भगवद्गीता महात्म्यं समाप्तम्। अथ स्कंद पुराणे अवंति खंडे श्रील व्यासदेव कृत गीता महात्म्य गीता सुगीता किमन्यि कर्तव्या किमन्यै शास्त्र विस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद् विनिश्रिता सर्वशास्त्रमयी गीता सर्वदेवमयी यतः सर्वधर्ममयी अस्मात् तस्मादेतां समभ्यसेत्। शालग्राम शिलाग्रे तु गीताध्यायं पठेत् तु यः मन्वंतर सहस्राणि वसते ब्रह्मण पुरे हत्वा हत्वा जगत सर्वं उषित्वा सचराचरं पापैर्न लिप्यते चैव गीताध्यायी कथंचन तेनष्टं क्रतुभिः सर्वैरदत्तं तेन गवायुतं गीतामभ्यस्यता नित्यं तेनाप्त पदमव्ययं गीताध्यायं पठेद यस्तु श्लोकं श्लोकार्धमेव वा भवपाप विनिर्मुक्तो याति विष्णुः परं पदम्। यो नित्यं विश्वरूपाख्यमध्यायं पठति द्विजः विभूतिं देवदेवस्य तस्य पुण्यं वदाम्यहं वेदैरधीतैर्यत् पुण्यं सेतिहासैः पुरातनैः श्लोकेनैकेन तत् पुण्यं लभते नात्र संशयः। ब्रह्मस्तंभपर्यन्तं जगत तृप्तिं करोति स विश्वरूपं सदाध्यं विभूतिं च पठेत्तु यः अहन्यहन्यो मर्त्यो गीताध्यायं पठेत्तु वै 32 पराधांस्तु क्षमते तस्य केशवः लिखित्वा वैष्णवानां च गीताशास्त्रं प्रयच्छति दिने दिने च यजते हरिं चात्र न संशयः। चतुर्णामेव वेदानां सारमुद्धृत्य विष्णुना त्रैलोक्यस्योपकाराय गीताशास्त्रं प्रकाशितं भारतामृत सर्वस्वं विष्णुर्वक्ताद् विनिश्रितं गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते धर्मं चार्थं च कामं च मोक्षं चापिच्छता सदा श्रोतव्या पठनीया च गीता कृष्ण मुखोद्गता। यो नरः पठते नित्यं गीताशास्त्रं दिने दिने विमुक्तः सर्वपापेभ्यो याति विष्णुः परं पदम्। इति स्कंदपुराणे अवंति खंडे श्रील व्यासदेव कृत गीता महात्म्यम्। अथ श्री शंकराचार्य प्रणीत गीता महात्म्यम्। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णुः पदमवाप्नोति भयशोकादिवर्जित। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्म कृतानि च मलिने मोचनं पुंसां जलस्नानं दिने दिने सकृत गीतामृतस्नानं संसारमलनाशनं। गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद् निःसृता भारतामृत सर्वस्वं विष्णुर्वक्ताद् विनिश्रितं गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदा गावो दोग्धा गोपालनंदनः पार्थवत्स सुधीर्भोक्ता दुग्धं गीतामृतं महत। एकं शास्त्रं देवकी पुत्रं गीतमेको देव देवकी पुत्रेव एको मंत्रस्तस्य नामानि यानि कर्माप्यकं तस्य देवस्य सेवा। हरे कृष्ण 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 हरे हरे राम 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 हरे हरे। इति श्री शंकराचार्य प्रणीत गीता महात्म्यम्। ओम नमो भगवते वासुदेवाय। एतत् सर्वं श्री कृष्णार्पणमस्तु एतत् सर्वं श्री कृष्णार्पणमस्तु एतत् सर्वं श्री कृष्णार्पणमस्तु। हरि ओम तत्सत्। जय जय श्री राधे।